ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 2। मूर्तिः हि धर्मगृहिणी। मूर्तिः हि धर्मगृहिणी। मूर्तिर्हि धर्मगृहिणी। मूर्तिर्हि धर्मगृहिणी। सुषुवे भवन्तं। सुषुवे भवन्तं। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नारायणं नरसखं नरसखं महित अनुभावं महित अनुभावं महितानुभावं महितानुभावं। नारायणं नरसखं महितानुभावं। नारायणं नरसखं महितानुभावं। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावं। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावं। यज्जन्मनि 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 प्रमुदिताः प्रमुदिताः। यज्जन्मनि प्रमुदिताः यज्जन्मनि प्रमुदिताः। कृततूर्यघोषाः कृततूर्यघोषाः। यज्जन्मनि प्रसुदिताः कृततूर्यघोषाः। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः। पुष्प उत्करान् पुष्प उत्करान् पुष्पोत्करान् पुष्पोत्करान् प्रववृषुः नुनुवुः सुरौघाः। प्रववृषुः नुनुवुः सुरौघाः। प्रववृषुर्नुनुवः सुरौघाः। प्रववृषुर्नुनुवुः सुरौघाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावं। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावं। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिता कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं। नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिता कृततूर्यघोषाः। पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः।